ज्ञानाय नमः वैराग्याय नमः अधिसज्जने नमः ब्रह्मणे महालक्ष्मी नमः उदयाय नमः शिरसि स्वाहा शिखाय पूर्णकवचाय नेत्राभ्यम् अस्त्राय फणं कुसंगृहीत्वा ओं घोरस्संविनश्यतिरसि विश्वधाय विश्वस्य पवनधरित्री परिविजच्छम्रविधृशूलवाली अष्टानभिन्नभिन्नमानः ओं नमो नमः आदित्याय नमः भयामि यत्रागच्छ ओं इंद्रादिं दधति कपाले भो नमः इंद्रादिं दधति कपाला भयामि यत्रागच्छ ओं ग्रामदेवतायै नमः ग्रामदेवती आभयामि ग्रामदेवतीं यत्रागच्छ याधने मत्पमुद्रां जलधारां मुखनाशः अर्चनगन्धेन प्रियदान् ॐ गङ्गणपतये नमः आद्यं नमः आद्यमुद्रां तदेत्वां जलधारां नत्वां मुखवासः गन्धे जलधारां मुखवासः ॐ गङ्गणपतये नमः मुखे मधुवर्तं स्वधः मधुवर्तमुद्रां तदेत्वां जलधारां मुखवासः आर्चनगन्धेन प्रियदान् ॐ गङ्गणपतये नमः सहस्राय सहस्रमानसोऽहूमि सर्वदं द्रष्टाङ्गदिष्टो ददङ्गलौ पुरुषो एवेदं सर्वतो वदङ्ग जडभाग्यं जगन्ननाथरोहित्यङ्ग एनावानस्य महिमातो यायान्